उत्तरं जत् समुद्रश्च हिमाद्रश्च दक्षिणं वर्षं तद्भारत नाम भारतीयन्त्र सन्तति। ॐ भारत माताय नमः। ॐ भारत माताय नमः। ॐ भारत माताय नमः। दीपं ज्योति परं ज्योति दीपं ज्योति जनार्दनं दीपं ज्योति हरति पापं सन्ध्यादीपं नमस्तुते। ॐ शान्ति ॐ शान्ति ॐ शान्तिः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति ॐ शान्ति ॐ ଶାନ୍ତି। ପ୍ରଭୁ, ଏ କରୋନା ମହାମାରୀରୁ ବିଶ୍ୱକୁ ରକ୍ଷା କରନ୍ତୁ। ସର୍ବେ ଭବନ୍ତୁ ସୁଖିନଃ, ସର୍ବେ ସନ୍ତୁ ନିରାମୟା, ସର୍ବେ ଭଦ୍ରାଣି ପଶ୍ୟନ୍ତୁ ମା। ଶାନ୍ତି ଶାନ୍ତି ଶାନ୍ତି।